ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ಓಂ ಲಲಾಟ ನಯನಾರ್ಚಿತಾಯೈ ನಮಃ. ஸ்ரீமத்தேவி பாகவத மகாபுராண மூல பாராயணம் ஸ்கந்தம் 6 அத்தியாயம் 16 பேராசையின் விளைவு. ஓம் நமச்சண்டிகாயை. जनमेजय उवाच कुले कस्य समुत्पन्नाः क्षत्रियाः हैहयाश्च ते ब्रह्महत्या मनादृत्य निजग्नुर्भार्गवां च ये वैरस्य कारणं तेषां किं मे ब्रूहि पितामह निमित्तेन विना क्रोधं कथं कुर्वन्ति सत्तमाः वैरं पुरोहितैः सार्धं कस्मात् तेषामजायत नाल्पहेतोर्हि तद्वैरं क्षत्रियाणां भविष्यति अन्यथा ब्राह्मणान् पूज्यान् कथं जग्नुरसुनागसः बाहुजा बलवन्तोऽपि पापपि भीता कथं न ते स्वल्पे अपराधे को हन्याद् वाटवान् क्षत्रियर्षभः सन्देहो मे मुनिश्रेष्ठे कारणं वक्तुमर्हसि सूतोवाच इति पृष्टस्तदा तेन राज्ञा सत्यवती स्वतः उवाच परमप्रीतः कथां संस्मृत्य चेतसा व्यासोवाच शृणु पारीक्षिते वार्तां क्षत्रियाणां पुरातनीम् आश्चर्यकारिणीं सम्यग् विदितां च पुरा मया कार्तवीर्येति नाम्नाभूत् दैहयत् पृथिवीपतिः सहस्रबाहु बलवान् अर्जुनो धर्म तत्परः दत्तात्रेयस्य शिष्यो भूत् अवतारो हरेरिव सिद्ध सर्वार्थदक्षाक्तो भृगूणां याज्य एव सः यज्वा परमधर्मिष्ठः धनिनस्ते द्विजा जाता भृगवो नृपदानवः हयरत्न समृद्धयाढ्या सञ्जाता प्रतिता भुवि स्वर्या ते नृपशार्दूले कार्तवीर्यार्जुने पुनः हैहया निर्धना जाताः कालेन महता नृपधनकार्यं समुत्पन्नं हैहयानां कदाचन याचिष्णवोऽभिजग्मुस्तान् भृगुंस्ते हैहया नृप विनयं क्षत्रिया कृत्वाप्ययाचन्द धनं बहु न ततुस्ते लोभार्ता नास्ति नास्तीति वादिनः भूमौ च निदतु केचित् भृगवो धनमुत्तमं ततु केचित् द्विजादिभ्यो ज्ञात्वा क्षत्रियतो भयं कृत्वा स्थानान्तरे द्रव्यं ब्राह्मण याज्ञां च दुःखितान् दृष्ट्वा न ददुर्लोभमोहिताः पलायित्वा गता सर्वे गिरिदुर्गानुपश्रिताः ततते हैहयास्तात् दुःखिता कार्यगौरवात् भृगूणामाश्रमान् जग्मुः द्रव्यार्थं क्षत्रियर्षभाः भृगुंस्तु निर्गतान् वीक्ष्य शून्यां त्यक्त्वा गृहानत च कनुर्भूतलं तत्र द्रव्यार्थं हैहया वृषं कनकादिकतं वित्तं केनचित् भृगुवेश्मनिः ददृशु क्षत्रिया सर्वे तद्वित्तं श्रमकर्षिताः यत्र यत्र समुत्पन्नं पूरि द्रव्यं महीदलात् तथा ते पार्श्वभागस्थ ब्राह्मणानां गृहाण्यपि निर्भित्य हैहया द्रव्यं अतिचिन्वत्सु विप्राणां भवन्नान्ये श्रुतं बहु निजग्नुष्ठाञ्चरै गोपात् वाटवान् शरणागतान् ययुस्ते गिरिदुर्गां च यत्र वै भृगवस्थिताः गर्पादनुकृतञ्चाश्च चेरुश्चैव महीमिमां प्राप्तान् भृगून् सर्वान् निजग्नोर्निशितैः शरैः आपालवृद्धान् परान् अवमन्य च पातकम् एवमुत्पाट्यमानेषु भार्गवेषु यतस्ततः अन्यर्गर्भाच्च नारी गृहीत्वा हैहया वृषं रुरुतुस्ता स्त्रियः कामं कुरर्य इव दुःखिताः गर्भाच्चक्रन्थिता यासां क्षत्रियैः पापनिश्चयैः अन्येभ्याहुश्चतान् दृप्तान् मुनयः तीर्थवासिनः अयुक्तमेतदारब्धं भवद्भिः कर्म गर्हितं यद्गर्भान् भृगुपत्नीनां निहन्यु क्षत्रियर्षभाः अद्युग्रपुण्यपापानामिहैव फलमाप्नुयात् तस्माज्जुगुप्सितं कर्म त्यक्तव्यं भूतिमिच्छत दानाहोर्हैहया क्रुद्धा मुनीन तदया परान् भवन्तः साधवः सर्वे नार्थज्ञा पापकर्मणां येभिर्हृतं धनं सर्वं पूर्वजानां महात्मनां वञ्चयित्वा चलाभिज्ञैर्मार्गे पाठचै
शरैरिव एते प्रातारका दम्बा तादृशा भगवृत्तयः उत्पन्ने च महाकार्ये प्रार्थिता विनयेन तेन दतु प्रार्थितं विप्राः पादवृद्धव्यापि च याचिताः धनं प्राप्तं कार्ये वीर्याद्रक्षितं केन हेतुना न कृता कृतवक्किं धैर्धानं चार्तिषु पूरिशः न सञ्चितव्यं विप्रैतु धनं क्वापि कदाचन यष्टव्यं विधिवत् ध्येयं भोक्तव्यं च यथा सुखं द्रव्ये च उरभयं प्रोक्तं तथा राजभयं द्विजाहवन्नेर्भयं महाघोरं तथा दुर्दभयं महत् येन केनाप्युपायेन धनं त्यजति रक्षकम् अथवा सौमृतो याति द्रव्यं त्यक्त्वा ह्यसत्गतिं पातवृद्धया तथास्माभिः प्रार्थितं विनयान्वितैः तथापि लोभसन्दिग्धैः न दत्तं न पुरोहितैः दानं भोगस्तथा नाशो धनस्य गतिरीदृशी न दाता न च यो भोक्ता कृपणो गुप्ति तत्परः राज्ञासौ सर्वथा दण्ड्यो वञ्चको दुःखपाङ् नरः तस्माद्वयं गुरुनेतान् वञ्चकान् ब्राह्मणादमान् हन्तुं समुद्यता सर्वे न क्रोतव्यं महात्मभिः व्यासोवाच इत्युक्त्वा हेतुमद्वाक्यं दानाश्वास्य मुनीनत विचेरुश्च विचिन्वाना भृगुदाराननेकशः भयार्ता भृगपत्न्यस्तु हिमवन्तं दरादरं प्रपेदिरेरुदन्त्यच्च वेपमाना कृशाभृशम् एवं ते हैहयर्विप्रोः पीडिता धनकामुकैः निहता च यथा कामं सम्प्रदै पापकर्मभिः लोभ एव मनुष्याणां सर्वपापस्य मूलं हि सर्वदा तृष्णयान्वितः विरोधकृत्रिवर्णानां सर्वार्थे कारणं तथा लोभाद्यजन्ति धर्मं वै कुलधर्मं तथैव हि मातरं भ्रातरं हन्ति पितरं बान्धवं तथा गुरुं मित्रं तथा भार्यां पुत्रं च भगिनीं तथा लोपाविष्टो न किं कुर्यात् कृत्यं पापमोहितः क्रोधात् कामादहङ्काराल्लोभ एव महारिभुः प्राणां जयति लोभेन किं पुनः स्यादनावृतं पूर्वजास्ते महाराज धर्मज्ञा सत्पथे स्थिताः पाण्डव गौरवा चैव लोभेन निधनं गताः यत्र भीष्मश्च द्रोणश्च कृपकर्णश्च तथापि युद्धमद्युग्रं कृतं तैश्च परस्परं कुटुम्ब कदनं भूरि कृतं लोभातुरैरिः हतो द्रोणो हतो भीष्मः तथैव पाण्डवात्मजाः भ्रातरः पितरः पुत्राः सर्वे वै निहतारणे तस्माल्लोभाभिभूतस्तु किं न कुर्यान्नरः किल हयैर्निहता सर्वे भृगवपापबुद्धिभिः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रायां संहितायां षष्ठस्कन्धे हयैर्दानाः हरणेन सह भृगूणां वधवर्णनं नाम षोडशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।